सागरमनादृश्यम् अतिक्रम्य महाबलः त्रिकूटस्य तटे लङ्कां स्थितां स्वस्थो ददर्शः। ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्थितस्तत्र बभौ पुष्पमयो यथा योजनानां शतं श्रीमान् स्थित्वात्युत्तमविक्रमः अनिश्वसन् कपिस्तत्र न ग्लानिमधिगच्छति शतान्यहं योजनानां क्रमेयं सुबहून्यपि किं पुनः सागरस्यान्तं सङ्ख्यातं शतयोजनं च तु वीर्यवतां श्रेष्ठ प्लवतामपि चोत्तमः जगामवेगवान् लङ्कां लङ्घयित्वा महोदधिं शाद्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति च मध्येन जगामनगवन्तचि शैलांश्च तरुभिश्चन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः स तस्मिन्नचले तिष्ठन् वनानुपवनानि च नगाग्रे च तां लङ्कां ददर्श पवनात्मजः सरलान् कर्णिकारांश्च खर्जूरां च सुपुष्पितान् प्रियालान् मुचुलिन्दांश्च कुटजान् केतकानपि त्र्यङ्गून् गन्धपूर्णांश्च नीपान् सप्तच्चदानपि असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् पवनाधूतमस्तकान् हंसकारण्डवाकीर्णा वापी पद्मोत्पलायुताः आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वर्थुफलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां परिगाभिः सपद्माभिः स्तोत्पलाभैरलङ्कृतां सीतापहरणार्थेन रावणेन सुरक्षितां समन्ताद्विचरद्भिश्च राक्षसैकामरूपिभिः काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं गृहैश्च गृहसङ्काशैः शारदाम्बुदसन्निभैः पाण्डुराभिः प्रतोलीभिरुच्चाभिरभिसंवृताम् अट्टालकशताकीर्णां पताकाध्वजमालिनीं तोरणैः काञ्चनैर्दीप्तां लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्कां दिविदेव पुरीमिव गिरिमूर्ध्नि स्थितां लङ्कां पाण्डुरैर्भवनैः शुभैः तददर्श कपिः श्रीमान् पुरमाकाशगं यतां पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानम् इवाकाशे ददर्श हनुमान् पुरीं वप्रप्राकार जगनां विपुलाम्बूनवाम्बरां शतघ्निशूलकेशान्ताम् अट्टालकवतंसकां मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासनिलयप्रख्याम् आलिखन्तीमिवाम्बरां दीयमानामिवाकाशम् उच्छ्रितैर्भवनोत्तमैः सम्पूर्णां राक्षसैर्घोरैर्नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराद्युषितां पुरां दंष्ट्रिभिर्बहुभिः शूरैः शूलपट्टिशपाणिभिः रक्षितां राक्षसैर्घोरैर्गुहामाशीविषैरिव तस्याश्च महतीं गुप्तिं सागरं च निरीक्ष्य सः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयो गविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां तु विषमां दुर्गां लङ्कां रावणपालितां
प्राप्यापि स महाबाहुः किं करिष्यति राघवः अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्नामेव हि गतिर्वानराणां महात्मनां वालीपुत्रस्य नीलस्य मम राज्ञस्य धीमतः यावज्जानामि वैदेहीं यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदयते रथः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गतां लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनुमान् चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यं रामस्य विदितात्मनः एकामेकश्च पश्येयं प्रहिते जनकात्मजाम् भूताश्चार्ता विपद्यन्ते देशकालविरोधिताः विप्लवं दूतमासाद्य तमसूर्योदये यताम् अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् मयि दृष्टे तु रक्षोभि रामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र न ज्ञातश्चरेदिति मतिर्मम न ह्यस्य विदितं किञ्चित् राक्षसानां बलीयसाम् इहां यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशम् उपयास्यामि भर्तुरर्थश्च हीयते तदहं स्वेन रूपेण रजन्यां रस्वतां गतः लङ्काम् अभिगमिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्यादर्शनोत्सुकः सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान् तूर्णम् उत्प्लुत्य वीर्यवान् प्रविवेश पुरीं रम्यां सुविभक्तमहापतां प्रासादमाला विततां स्तम्भैः काञ्चनराजतैः शातकुम्भमयैर्जालैर् गन्धर्वनगरोपमां सप्तभौमाष्टभौमैश्च प्रददर्श महापुरीं तलैः स्फाटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैडूर्यमणिचित्रैश्च मुक्ताजालविभूषितैः तलैः सुशुभिरेतानि भवनान्यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्काम् उद्योतयामासु सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकारां
दृष्ट्वा लङ्कां महाकपिः आसीत् विषण्णो हृष्टश्च वैदेह्य दर्शनोत्सुकः स पाण्डुरोद्विग्ध विमान मालिनीं महार्हजाम्बूनदजालतोरणाम् यशस्विनीं रावणबाहुपालिताम् शपाचरैर्भीमबलैः समावृताम् चन्द्रोऽपि साशिव्यमिवास्य कुर्वन् तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकमुत्तिष्ठते नैकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णम् उद्गच्छमानं व्यवभासमानं ददर्श चन्द्रं स कविप्रवीरः पोप्लूयमानं सरसीवहंसम् इति श्रीमद् रामायणे सुन्दरकाण्डे द्वितीयः सर्गः।